श्रीमद्भागवत महापुराणम् तृतीयस्कन्धः अथ नवमोऽध्यायः। ब्रह्मोवाच ज्ञातोऽसि मेद्य सुचिराननुदेहभाजान् न ज्ञायते भगवतो गतिरित्यवद्यम् नान्यत्वदस्ति भगवन्नपि तन्न शुद्धम् मायागुणव्यतिकराद्यदुरुर्विभासि रूपं यदेतदवबोधरसोदयेन शश्वन्निवृत्ततमसदनुग्रहाय आदौ गृहीतमवतारशतैकबीजै यन्नाभिपद्मभवनादहमाविरासम् नातः परं परमयद् भवतः स्वरूपमानन्दमात्रमविकल्पमवेद्धवर्चः पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमदस्त उपाश्रितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्यानेऽस्मनो दर्शितन्त उपासकानां तस्मै नमो भगवते नु विधेम तुभ्यै यो नादृतो नरकभाग्भिरसत् प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धै जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतं भक्त्या गृहीतचरणः परया च तेषान् नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसाम् तावद्भयन्द्रविणदेहसुहृन्निमित्तं शोकस्पृहा परिभवो विपुलश्च लोभः तावन्ममीत्यसदवग्रहार्तिमूलै यावन्न तेऽङ्घ्रिमभयं प्रवृणीत लोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाद्विमुखेन्द्रियाये कुर्वन्ति कामसुखलेशलवायदीना लोभाभिभूतमनसो कुशलानि शश्वत् क्षुत्रुत्रिधातुभिरिमामुहुरर्द्यमानाः शीतोष्णवातवर्षैरितरेतरा च कामाग्निनाच्युतरुषा च सुदुर्भरेण संपश्यतो मनौरुक्रमसीद
विदते मे यावत् पृथक् त्वमिदमात्मन इन्द्रियार्थ मायाबलं भगवतो जन ईश पश्येत् तावन् संसृतिरसौ प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहौ वहति क्रियार्था अह्न्यापृतार्थकरणानिशि निश्चयाना नानामनोरथधिया क्षणभग्ननिद्राः दैवाहतार्थरचनारुषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वं भावयोगपरिभावितरुत्सरोज आसे श्रुते क्षितपथो ननु नाथ पुंसाम् यद्यद्धिया तौरुगाय विभावयन्ति तत्तद् वपुः प्रणयसि सदनुग्रहाय नातिप्रसीदति तथोपचितोपचारै राराधितसुरगणैर्हृदि बद्धकामैः यत्सर्वभूतदयया सदलभ्ययैको नानाजनेष्वहितस्सुहृदन्तरात्मा पुंसामतो विविधकर्मभिरध्वराद्यैर्दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितः कर्हि चिद्ध्रियते न यत्र शश्वत्स्वरूपमहसैव निपीतभेद मोहाय बोधधिषणाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीला रासाय ते नम इदै चक्रुमीश्वराय यस्यावतारगुणकर्मविडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यपावृतमृतन्तमजं प्रपद्ये यो वा अहै च गिरिशश्च विभुस्वयै च स्थित्युद्भवप्रलयहेतव आत्ममूलम् भित्त्वा तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययन्त्वदुदिते भवदर्चने स्वे
यस्तावदस्य बलवानिह जीविताशां सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै। यस्माद्बिभीम्यहमपि द्विपरार्धधिष्ण्य मध्यासितः सकललोकनमस्कृतं यत् तेऽपि तपो बहुसवो वरुरुत्समानस्तस्मै नमो भगवते धीमखाय तुभ्यम्। तिर्यं मनुष्यविबुधादिषु जीवयोनिष्वात्मेच्छयात्मकृतसेतुपरीप्सया यः रीनिरस्तरतिरप्यवरुद्धदेहस्तस्मै नमो भगवते पुरुषोत्तमाय। यो विद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः अन्तर्जले हि कशिपुस्पर्शानुकूलां भीमोर्मिमालिनि जनस्य सुखं विवृण्वन् यन्नाभिपद्मभवनादहमासमीड्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थभवाय योग निद्रावसानविकसन्नलिनीक्षणाय। सोऽहं समस्तजगतां सुहृदेक आत्मा सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मीदृशमनुस्पृशताद्यथाहं स्रक्ष्यामि पूर्ववदिदं प्रणतः प्रियोऽसौ। एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत्करिष्यति गृहीतगुणावतारः तस्मिन् स्वविक्रममिदं सृजितोऽपि चेतो युञ्जीतकर्मशमलै च यथा विजय्या। नाभिहृदादिह सतोऽम्भसि यस्य पुंसो विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रमिदमस्य विवृण्वतो मे मारीरिषिष्टनिगमस्य गिरा विसर्गः। सोऽसावदभ्रकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुह विजृम्भन् उत्थाय विश्वविजयाय च नो विषादं माद्व्यागिरापनयतात् पुरुषः पुराणः। मैत्रेय उवाच स्वसम्भवन्निशां यैवन्तमुपगम्यते
तपो विद्यासमाधिभिः यावन्मनोवचस्तुत्वा विररामसखिन्नवत् अथाभिप्रीतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसन्तेन कल्पव्यतिकराम्भसा लोकसंस्थानविज्ञान आत्मनः परिखिद्यतः तमाहागाधया वाचा कश्मलं शमयन्निव। श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावः तन्मया पादितं यग्रे यन्मां प्रार्थयते भवान्। भूयस्त्वन्तपातिष्ठ विद्यायै चैव मदाश्रया ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान्। तत आत्मनि लोके च भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन्मयि लोकांस्त्वमात्मनः। यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रतिचक्षीतमाल्लोको जह्यात्तर्येव कश्मलम्। यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वाराज्यमृच्छति। नानाकर्मवितानेन प्रजा बह्वीसि सृक्षतः नात्मावसीदत्यस्मिंस्ते वर्षीयान्मदनुग्रहः। ऋषिमाद्यन्न बध्नाति पापीयांस्त्वां रजो गुणः। यन्मनोमयि निर्बद्धं प्रजासंसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनां। यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्विचिकित्सायामात्मा मे दर्शितो बहिः। नालेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कर्थाङ्गमत्स्तोत्रं मत्कथाभ्युदयाङ्कितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः। प्रीतोऽहमस्तु भद्रन्ते लोकानां विजयेच्छया यदस्तौषीर्गुणमयन् निर्गुणं मानुवर्णयन्। य एतेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदेय
सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैर्दानैर्योगसमाधिना राधन्निःश्रेयसं पुंसां मत्प्रीतिस्तत्त्वविन्मतम् अहमात्मात्मनान्धातः प्रेष्ठः सन् प्रेयसामपि अतो मयि रतिं कुर्याद्देहादिर्यत्कृते प्रियः सर्ववेदमयेनेदमात्मनात्मात्मयोनिना प्रजासृजयथा पूर्वै याश्च मय्यनुशेरते। मैत्रेय उवाच तस्मै वै जगत्स्रष्टे प्रधानपुरुषेश्वरः व्यज्येदं स्वेन रूपेण कैजनाभस्तिरो दधे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः। सर्वं श्रीनारायणार्पणमस्तु।